अथ पुरुषसूक्तेन महाभिषेकः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यदिष्ट दिशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुं च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत् पुरुषः पादोऽसेहा भवात् पुनः ततो विश्वं यक्रामत शासनानसने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अच्छरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्याशिदाज्यं ग्रीष्म इद्मश्य रद्दविः सप्ताशासन् परिदयः त्रिसप्तसमिदकृतः देवा यद्यज्ञं तन्मानः अवज्ञं पुरुषं पशुं तं यज्ञं वैरिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयच्चये तस्मादज्ञा सर्वभूतः संवृतं बृषदाज्यं पशुगुं स्तागं चक्रे वायव्यान् अरण्यान् ग्राम्याच्चये तस्मादज्ञा सर्वभूतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गाहोः जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्न कृतः ऊरु तदस्य यद्वैशः पद्म्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रक्षाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षं शिष्णोदौ समवर्तत पद्म्यां भूमिर्दिशः श्रोत्रात् तथा लोकागम अकल्पयन् वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते दाता पुरस्ताद्य मुदा जहार शक्रप्रविद्वान् प्रदिशच्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्या पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्तु देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत प्रतिवैरसाच्च विश्वकर्मण समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसत्परस्तात् तमेवं विद्वानमृत ह्यः भवति नान्या पन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीना पदमिच्छन्ति वेदसः यो देवेभ्यो आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्रह्मे रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ऋच्छते लक्ष्मीश्च पौत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो याप्तम् इष्टं मनीषाण आमं मनीषाण सर्वं मनीषाण ओम
ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ. ಓಂ ತಚ್ಚಂ ಯೋ ರಾವೃಣೀಮಹೇ ಗಾತುಂ ಯಜ್ಞಪತಯೇ ದೈವೀ ಸ್ವಸ್ತಿರಸ್ತು ನಃ. ಸ್ವಸ್ತಿರ್ಮಾನುಷೇಭ್ಯಃ ಊರ್ಧ್ವಂ ಜಿಗಾತು ಭೇಷಜಂ. ಶಂ नो ಅಸ್ತು ದ್ವಿಪದೇ ಶಂ ಚತುಷ್ಪದೇ. ಓಂ ಸಹನಾವವತು ಸಹನೌ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂ ಕರವಾವಹೈ ತೇಜಸ್ವಿನಾವಧೀತಮಸ್ತು ಮಾ ವಿದ್ವಿಷಾವಹೈ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ. ಇತಿ ಪುರುಷಸೂಕ್ತಂ.